श्री गणेशाय नमः। अथ श्री लक्ष्मी स्तोत्रम्। इन्द्र उवाच। ॐ नमः कमलवासिन्ये नारायण्ये नमो नमः। कृष्णप्रियायै सारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्रै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदात्रे च हर्षदात्रे नमो नमः। कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्त्यधिष्ठातृदिव्यै महादिव्यै नमो नमः। सन्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठेया महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेः राजलक्ष्मीर्नपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिषा गवां माता दक्षिणा यज्ञकामिनी अदितिर्देव माता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्य प्रदा परा। यया विना जगत्सर्वे भस्मीभूतमशारकम् जीवनृतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाव्यो बान्धवैर्बान्धवः सदा। त्वया हीनो बन्धुहीनस्त्वया युक्तः सबान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी तथा माता स्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपता। मातृहीनस्नान्धस्तु स चेज्जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम्। सुप्रसन्नस्वरूपा त्वं मां प्रपन्ना भवाम्बिके वैरिग्रस्तां च विषयां देहि मह्यं सनातनी। वयं यावत् त्वया हीना बन्धुहीनश्च भिक्षुका सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो मह्यं च देहि वै। कामं देहि मतिं देहि भोगां देहि हरिप्रिये ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितम्। प्रभावां च प्रतापां च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमेश्वरमेव च। इत्युक्ता च महेन्द्रस्य सर्वैः सुरगणैः सह प्रणमामशाश्रुनेत्रो मूर्धाञ्चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मस्य केशवः सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां। केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसन्दती। ययुर्देवाश सन्तुष्टा स्वां स्वां स्थानाञ्च नारद। देवी ययो हरे स्थानं हृष्टा शिरोदशायिनः। ययुतश्चैय स्वगृहं ब्रह्मेशानौ च नारद। दत्त्वा शुभाशिषां तौ च देवेभ्यः प्रीतिपूर्वकाम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान्। सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः। पञ्चलक्षजपेन्नैव स्तोत्रसिद्धिर्भवेन्नृणाम्। सिद्धिस्तोत्रं यदि पठेन्मासमेकं च संयतः महासुखी च राजेन्द्रो भविष्यति निसंशयः। ॐ नमः कमलवासिन्ये नारायण्ये नमो नमः। कृष्णप्रियायै सारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्रै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदात्रे च हर्षदात्रे नमो नमः। कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्त्यधिष्ठातृदिव्यै महादिव्यै नमो नमः। सन्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठेया महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेही राजलक्ष्मीर्नपालये गृहलक्ष्मीश गृहिणां गेहे च गृहदेवता सुरभिषा गवां माता दक्षिणा यज्ञकामिनी अदितिर्देव माता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्य प्रदा परा। यया विना जगत्सर्वे भस्मीभूतमशारकम् जीवन्मृतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाव्यो बान्धवैर्बान्धवः सदा। त्वया हीनो बन्धुहीनस्त्वया युक्तः सबान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी तथा माता स्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपता। मातृहीनस्नान्धस्तु स चेज्जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम्। सुप्रसन्नस्वरूपा त्वं मां प्रपन्ना भवाम्बिके वैरिग्रस्तां च विषयां देहि मह्यं सनातनी। वयं यावत् त्वया हीना बन्धुहीनस्य भिक्षुका सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये। राज्यं देहि श्रियं देहि वलं देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो मह्यं च देहि वै। कामं देहि मतिं देहि भोगां देहि हरिप्रिये। ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितम्। प्रभावां च प्रतापां च सर्वाधिकारमेव च। जयं पराक्रमं युद्धे परमेश्वरमेव च। इत्युक्ता च महेन्द्रस्य सर्वैः सुरगणैः सह। प्रणमाम साश्रुनेत्रो मूर्धां चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मस्य केशवः। सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां। केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसन्दती। ययुर्देवाश सन्तुष्टा स्वं स्वं स्थानां च नारद। देवी ययो हरे स्थानं हृष्टा शिरोदशायिनः। ययुतश्चैय स्वगृहं ब्रह्मेशानौ च नारद। दत्त्वा शुभाशिषां तौ च देवेभ्यः प्रीतिपूर्वकाम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः। कुबेरतुल्यः स भवेत् राजराजेश्वरो महान्। सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः। पञ्चलक्षजपेन्नैव स्तोत्रसिद्धिर्भवेन्नृणाम्। सिद्धिस्तोत्रं यदि पठेन्मासमेकं च संयतः। महासुखी च राजेन्द्रो भविष्यति निसंशयः। ॐ नमः कमलवासिन्ये नारायण्ये नमो नमः। कृष्णप्रियायै सारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्रै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदात्रे च हर्षदात्रे नमो नमः। कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने। सम्पत्त्यधिष्ठातृदिव्यै महादिव्यै नमो नमः। सन्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठेया महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे। स्वर्गलक्ष्मीरिन्द्रगेही राजलक्ष्मीर्नपालये। गृहलक्ष्मीश गृहिणां गेहे च गृहदेवता। सुरभिषा गवां माता दक्षिणा यज्ञकामिनी। अदितिर्देवमाता त्वं कमला कमलालये। स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता। त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा। शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा। क्रोधहिंसावर्जिता च वरदा च शुभानना। परमार्थप्रदा त्वं च हरिदास्यप्रदा परा। यया विना जगत्सर्वे भस्मीभूतमशारकम्। जीवन्मृतं च विश्वं च शवतुल्यं यया विना। सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी। यया विना न सम्भाव्यो बान्धवैर्बान्धवः सदा। त्वया हीनो बन्धुहीनस्त्वया युक्तः सबान्धवः। धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। तथा माता स्तनान्धानां शिशूनां शैशवे सदा। तथा त्वं सर्वदा माता सर्वेषां सर्वरूपता। मात्रहीनस्नान्धस्तु स चेज्जीवति दैवतः। त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम्। सुप्रसन्नस्वरूपा त्वं मां प्रपन्ना भवाम्बिके। वैरिग्रस्तां च विषयां देहि मह्यं सनातनी। वयं यावत् त्वया हीना बन्धुहीनश्च भिक्षुका। सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी। कीर्ति देहि धनं देहि यशो मह्यं च देहि वै। कामं देहि मतिं देहि भोगां देहि हरिप्रिये। ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितम्। प्रभावां च प्रतापां च सर्वाधिकारमेव च। जयं पराक्रमं युद्धे परमेश्वरमेव च। इत्युक्ता च महेन्द्रश्च सर्वैः सुरगणैः सह। प्रणमामशाश्रुनेत्रो मूर्धाञ्चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मस्य केशवः। सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां। केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसन्दती। ययुर्देवाश सन्तुष्टा स्वं स्वं स्थानाञ्च नारद। देवी ययो हरे स्थानं हृष्टा शिरोदशायिनः। ययुतश्चैय स्वगृहं ब्रह्मेशानौ च नारद। दत्त्वा शुभाशिषां तौ च देवेभ्यः प्रीतिपूर्वकाम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः। कुबेरतुल्यः स भवेत् राजराजेश्वरो महान्। सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः। पञ्चलक्षजपेन्नैव स्तोत्रसिद्धिर्भवेन्नृणाम्। सिद्धिस्तोत्रं यदि पठेन्मासमेकं च संयतः। महासुखी च राजेन्द्रो भविष्यति निसंशयः। ॐ नमः कमलवासिन्ये नारायण्ये नमो नमः। कृष्णप्रियायै सारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्रै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदात्रे च हर्षदात्रे नमो नमः। कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने। सम्पत्त्यधिष्ठातृदिव्यै महादिव्यै नमो नमः। सन्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठेया महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे। स्वर्गलक्ष्मीरिन्द्रगेहि राजलक्ष्मीर्नपालये। गृहलक्ष्मीश गृहिणां गेहे च गृहदेवता। सुरभिषा गवां माता दक्षिणा यज्ञकामिनी। अदितिर्देव माता त्वं कमला कमलालये। स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता। त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा। शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा। क्रोधहिंसावर्जिता च वरदा च शुभानना। परमार्थप्रदा त्वं च हरिदास्यप्रदा परा। यया विना जगत्सर्वे भस्मीभूतमशारकम्। जीवन्मृतं च विश्वं च शवतुल्यं यया विना। सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी। यया विना न सम्भाव्यो बान्धवैर्बान्धवः सदा। त्वया हीनो बन्धुहीनस्त्वया युक्तः सबान्धवः। धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। तथा माता स्तनान्धानां शिशूनां शैशवे सदा। तथा त्वं सर्वदा माता सर्वेषां सर्वरूपता। मातृहीनस्नान्धस्तु स चेज्जीवति दैवतः। त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम्। सुप्रसन्नस्वरूपा त्वं मां प्रपन्ना भवाम्बिके। वैरिग्रस्तां च विषयां देहि मह्यं सनातनी। वयं यावत् त्वया हीना बन्धुहीनस्य भिक्षुका। सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी। कीर्ति देहि धनं देहि यशो मह्यं च देहि वै। कामं देहि मतिं देहि भोगां देहि हरिप्रिये। ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितम्। प्रभावां च प्रतापां च सर्वाधिकारमेव च। जयं पराक्रमं युद्धे परमेश्वरमेव च। इत्युक्ता च महेन्द्रस्य सर्वैः सुरगणैः सह। प्रणमामशाश्रुनेत्रो मूर्धान् चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मस्य केशवः। सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां। केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसन्दती। ययुर्देवाश सन्तुष्टा स्वं स्वं स्थानाञ्च नारद। देवी ययो हरे स्थानं हृष्टा शिरोदशायिनः। ययुतश्चैय स्वगृहं ब्रह्मेशानौ च नारद। दत्त्वा शुभाशिषां तौ च देवेभ्यः प्रीतिपूर्वकाम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः। कुबेरतुल्यः स भवेत् राजराजेश्वरो महान्। सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः। पञ्चलक्षजपेन्नैव स्तोत्रसिद्धिर्भवेन्नृणाम्। सिद्धिस्तोत्रं यदि पठेन्मासमेकं च संयतः। महासुखी च राजेन्द्रो भविष्यति निसंशयः। ॐ नमः कमलवासिन्ये नारायण्ये नमो नमः। कृष्णप्रियायै सारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्रै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदात्रे च हर्षदात्रे नमो नमः। कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने। सम्पत्त्यधिष्ठातृदिव्यै महादिव्यै नमो नमः। सन्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठे या महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेही राजलक्ष्मीर्नपालये गृहलक्ष्मीश गृहिणां गेहे च गृहदेवता सुरभिसा गवां माता दक्षिणा यज्ञकामिनी अदितिर्देवमाता त्वां कमला कमलालये स्वाहा त्वां च हविर्दाने कव्यदाने स्वधा स्मृता त्वां हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वां नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा। यया विना जगत्सर्वे भस्मीभूतमशारकम् जीवन्मृतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाव्यो बान्धवैर्बान्धवः सदा त्वया हीनो बन्धुहीनस्त्वया युक्तः सबान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी तथा माता स्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपता मात्रहीनस्नान्धस्तु स चेज्जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम् सुप्रसन्नस्वरूपा त्वं मां प्रपन्ना भवाम्बिके वैरिग्रस्तां च विषयां देहि मह्यं सनातनी वयं यावत् त्वया हीना बन्धुहीनश्च भिक्षुका सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो मह्यं च देहि वै कामं देहि मतिं देहि भोगां देहि हरिप्रिये ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितम् प्रभावां च प्रतापां च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमेश्वरमेव च इत्युक्ता च महेन्द्रस्य सर्वैः सुरगणैः सह प्रणमामशाश्रुनेत्रो मूर्धाञ्चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मस्य केशवः सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसन्दति ययुर्देवाश सन्तुष्टा स्वं स्वं स्थानाञ्च नारद देवी ययो हरे स्थानं हृष्टा शिरोदशायिनः ययुतश्चैय स्वगृहं ब्रह्मेशानौ च नारद दत्त्वा शुभाशिषां तौ च देवेभ्यः प्रीतिपूर्वकाम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान् सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः पञ्चलक्षजपेन्नैव स्तोत्रसिद्धिर्भवेन्नृणाम् सिद्धिस्तोत्रं यदि पठेन्मासमेकं च संयतः महासुखी च राजेन्द्रो भविष्यति निसंशयः। ॐ नमः कमलवासिन्ये नारायण्ये नमो नमः। कृष्णप्रियायै सारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्रै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदात्रे च हर्षदात्रे नमो नमः। कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्त्यधिष्ठातृदिव्यै महादिव्यै नमो नमः। सन्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठेया महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेः राजलक्ष्मीर्नपालये गृहलक्ष्मीश गृहिणां गेहे च गृहदेवता सुरभिषा गवां माता दक्षिणा यज्ञकामिनी अदितिर्देव माता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा। यया विना जगत्सर्वे भस्मीभूतमशारकम् जीवन्मृतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाव्यो बान्धवैर्बान्धवः सदा त्वया हीनो बन्धुहीनस्त्वया युक्तः सबान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी तथा माता स्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपता मातृहीनस्नान्धस्तु स चेज्जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम्। सुप्रसन्नस्वरूपा त्वं मां प्रपन्ना भवाम्बिके वैरिग्रस्तां च विषयां देहि मह्यं सनातनी वयं यावत् त्वया हीना बन्धुहीनस्य भिक्षुका सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये। राज्यं देहि श्रियं देहि वलं देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो मह्यं च देहि वै कामं देहि मतिं देहि भोगां देहि हरिप्रिये ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितम् प्रभावां च प्रतापां च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमेश्वरमेव च इत्युक्ता च महेन्द्रस्य सर्वैः सुरगणैः सह प्रणमाम साश्रुनेत्रो मूर्धाञ्चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मस्य केशवः सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसन्दती ययुर्देवाश सन्तुष्टा स्वं स्वं स्थानाञ्च नारद देवी ययो हरे स्थानं हृष्टा शिरोदशायिनः ययुतश्चैय स्वगृहं ब्रह्मेशानौ च नारद। दत्त्वा शुभाशिषां तौ च देवेभ्यः प्रीतिपूर्वकाम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यां यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान्। सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः। 5,00,000 जपेन्नैव स्तोत्रसिद्धिर्भवेन्नृणाम्। सिद्धिस्तोत्रं यदि पठेन्मासमेकं च संयतः महासुखी च राजेन्द्रो भविष्यति निसंशयः। ॐ नमः कमलवासिन्ये नारायण्ये नमो नमः। कृष्णप्रियायै सारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्रै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदात्रे च हर्षदात्रे नमो नमः। कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्त्यधिष्ठातृदिव्यै महादिव्यै नमो नमः। सन्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठेया महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेही राजलक्ष्मीर्नपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिषा गवां माता दक्षिणा यज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा। यया विना जगत्सर्वे भस्मीभूतमशारकम् जीवन्मृतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाव्यो बान्धवैर्बान्धवः सदा। त्वया हीनो बन्धुहीनस्त्वया युक्तः सबान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी तथा माता स्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपता। मात्रहीनस्नान्धस्तु स चेज्जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम्। सुप्रसन्नस्वरूपा त्वं मां प्रपन्ना भवाम्बिके वैरिग्रस्तां च विषयां देहि मह्यं सनातनी। वयं यावत् त्वया हीना बन्धुहीनस्य भिक्षुका सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये। राज्यं देहि श्रियं देहि वलं देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो मह्यं च देहि वै। कामं देहि मतिं देहि भोगां देहि हरिप्रिये ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितम्। प्रभावां च प्रतापां च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमेश्वरमेव च। इत्युक्ता च महेन्द्रस्य सर्वैः सुरगणैः सह। प्रणमामसाश्रुनेत्रो मूर्धान् चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मस्य केशवः। सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसन्दती। ययुर्देवाश सन्तुष्टा स्वं स्वं स्थानां च नारद। देवी ययो हरे स्थानं हृष्टा शिरोदशायिनः। ययुतश्चैय स्वगृहं ब्रह्मेशानौ च नारद। दत्त्वा शुभाशिषां तौ च देवेभ्यः प्रीतिपूर्वकाम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान्। सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः। पञ्चलक्षजपेन्नैव स्तोत्रसिद्धिर्भवेन्नृणाम्। सिद्धिस्तोत्रं यदि पठेन्मासमेकं च संयतः महासुखी च राजेन्द्रो भविष्यति निसंशयः। ॐ नमः कमलवासिन्ये नारायण्ये नमो नमः। कृष्णप्रियायै सारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्रै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदात्रे च हर्षदात्रे नमो नमः। कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्त्यधिष्ठातृदिव्यै महादिव्यै नमो नमः। सन्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठेया महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेही राजलक्ष्मीर्नपालये गृहलक्ष्मीश गृहिणां गेहे च गृहदेवता सुरभिषा गवां माता दक्षिणा यज्ञकामिनी अदितिर्देव माता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा। यया विना जगत्सर्वे भस्मीभूतमशारकम् जीवन्मृतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाव्यो बान्धवैर्बान्धवः सदा। त्वया हीनो बन्धुहीनस्त्वया युक्तः स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी तथा माता स्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपता। मात्रहीनस्नान्धस्तु स चेज्जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम्। सुप्रसन्नस्वरूपा त्वं मां प्रपन्ना भवाम्बिके। वैरिग्रस्तां च विषयां देहि मह्यं सनातनी। वयं यावत्त्वया हीना बन्धुहीनश्च भिक्षुका सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये। राज्यं देहि श्रियं देहि वलं देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो मह्यं च देहि वै। कामं देहि मतिं देहि भोगां देहि हरिप्रिये ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितम् प्रभावां च प्रतापां च सर्वाधिकारमेव च। जयं पराक्रमं युद्धे परमेश्वरमेव च। इत्युक्ता च महेन्द्रश्च सर्वैः सुरगणैः सह प्रणमामशाश्रुनेत्रो मूर्धान् चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मस्य केशवः सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसन्दती। ययुर्देवाश सन्तुष्टा स्वं स्वं स्थानां च नारद। देवी ययो हरे स्थानं हृष्टा शिरोदशायिनः। ययुतश्चैय स्वगृहं ब्रह्मेशानौ च नारद। दत्त्वा शुभाशिषां तौ च देवेभ्यः प्रीतिपूर्वकाम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान्। सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः। पञ्चलक्षजपेन्नैव स्तोत्रसिद्धिर्भवेन्नृणाम्। सिद्धिस्तोत्रं यदि पठेन्मासमेकं च संयतः महासुखी च राजेन्द्रो भविष्यति निसंशयः। ॐ नमः कमलवासिन्ये नारायण्ये नमो नमः। कृष्णप्रियायै सारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्रै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदात्रे च हर्षदात्रे नमो नमः। कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्त्यधिष्ठातृदिव्यै महादिव्यै नमो नमः। सन्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठेया महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेहि राजलक्ष्मीर्नपालये गृहलक्ष्मीश गृहिणां गेहे च गृहदेवता सुरभिषा गवां माता दक्षिणा यज्ञकामिनी अदितिर्देव माता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्य प्रदा परा। यया विना जगत्सर्वे भस्मीभूतमशारकम् जीवन्मृतं च विश्वं च शवतुल्यं यया विना। सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी। यया विना न सम्भाव्यो बान्धवैर्बान्धवः सदा। त्वया हीनो बन्धुहीनस्त्वया युक्तः सबान्धवः। धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। तथा माता स्तनान्धानां शिशूनां शैशवे सदा। तथा त्वं सर्वदा माता सर्वेषां सर्वरूपता। मातृहीनस्नान्धस्तु स चेज्जीवति दैवतः। त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम्। सुप्रसन्नस्वरूपा त्वं मां प्रपन्ना भवाम्बिके। वैरिग्रस्तां च विषयां देहि मह्यं सनातनी। वयं यावत् त्वया हीना बन्धुहीनश्च भिक्षुका। सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी। कीर्ति देहि धनं देहि यशो मह्यं च देहि वै। कामं देहि मतिं देहि भोगां देहि हरिप्रिये। ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितम्। प्रभावां च प्रतापां च सर्वाधिकारमेव च। जयं पराक्रमं युद्धे परमेश्वरमेव च। इत्युक्ता च महेन्द्रस्य सर्वैः सुरगणैः सह। प्रणमामशाश्रुनेत्रो मूर्धाञ्चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मस्य केशवः। सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां। केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसन्दती। ययुर्देवाश सन्तुष्टा स्वं स्वं स्थानाञ्च नारद। देवी ययो हरे स्थानं हृष्टा शिरोदशायिनः। ययुतश्चैय स्वगृहं ब्रह्मेशानौ च नारद। दत्त्वा शुभाशिषां तौ च देवेभ्यः प्रीतिपूर्वकाम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः। कुबेरतुल्यः स भवेत् राजराजेश्वरो महान्। सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः। पञ्चलक्षजपेन्नैव स्तोत्रसिद्धिर्भवेन्नृणाम्। सिद्धिस्तोत्रं यदि पठेन्मासमेकं च संयतः। महासुखी च राजेन्द्रो भविष्यति निसंशयः।